घृतापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। गतदिने विचारितं यत् पंडितराजमते काव्यस्य चत्वारः भेदाः भवन्ति। काव्यभेदे न्यूनतापि समीचीना नास्ति। काव्ये त्रिधात्वं भवति इति उचितं नास्ति। एवं च काव्ये पंचधात्वं भवति, काव्यस्य पंचभेदाः सन्ति इत्यपि न वाच्यम्। यतोहि एकाक्षर पद्यानि यानि भवन्ति एकेनैव अक्षरेण समानेनैव अक्षरेण निर्मितानि यानि पद्यानि भवन्ति, यत्र यमकचित्रादयः अलङ्काराः भवन्ति, तानि पद्यानि काव्यस्य पंचमभेदरूपत्वेन गणयितुं न शक्यन्ते। यतोहि तत्र रमणीयार्थ प्रतिपादकत् शब्दत्वरूपं यत् काव्यस्य सामान्यं लक्षणं वर्तते तन्न गच्छति। एवं मम्मटादिभिः शब्दार्थ चित्रयोः भेदयोः चित्रत्वेन एकभेदत्वेन गणनं यत् अस्ति तदपि उचितं नास्ति। अर्थचित्रं शब्दचित्रापेक्षया उत्कृष्टं वर्तते। शब्दचित्रं च ततः अपकृष्टम् अस्ति। एते विचाराः पूर्वदिने कृताः। अद्य प्रथमं विचार्यते यत् यत्र शब्दजन्या चमत्कृतिः अर्थजन्या च चमत्कृतिः तुल्या भवेत्, द्वयोः एव चमत्कृत्योः प्राधान्यं भवेत्, तत्र काव्यस्य पंचमः भेदः स्वीकरणीयः अथवा न स्वीकरणीयः इति एकम् अद्य विचारणीयम् अस्ति। उत्तमोत्तम काव्यस्य पंच प्रकाराः भवन्ति, पंच भेदाः भवन्ति। कथम् इति अपरं विचारणीयम् अद्य वर्तते।
तत्र पूर्वं विचार्यते यत् यत्र शब्दचमत्कृतेः अपेक्षया अर्थचमत्कृतेः प्राधान्यं भवति तत्र तु मध्यम काव्यता स्वीकृता, किंतु यत्र अर्थचमत्कृतेः अपेक्षया शब्दजन्या चमत्कृतिः उत्कृष्टा भवति, प्रधानं भवति, तत्र अधमं चतुर्थं काव्यं स्वीकृतम्। अर्थजन्य चमत्कृतेः अपेक्षया शब्दजन्यायाः चमत्कृतेः प्राधान्ये काव्यस्य अधम नामकः चतुर्थः प्रकारः उक्तः। परन्तु यत्र शब्दजन्यायाः चमत्कृतेः अर्थजन्यायाः चमत्कृतेश्च गुणप्रधान भावः कल्पयितुं न शक्यते, उभयोः प्राधान्यं समानरूपेण भवति। तत्र काव्यस्य भेदः पंचमः भेदः स्वीकरणीयः भवति, किंतु पंडितराजेन उच्यते यत्र शब्दार्थ चमत्कृत्योः तुल्यता भवति, उभयोः प्राधान्यं भवति, न तु तयोः मध्ये उपस्कार्य उपस्कारक भावः संभवति। तत्काव्यं वस्तुतः मध्यमम् एव स्वीकरणीयम्। तत्र मध्यमता एव समीचीना अस्ति। अतएव अग्रे ग्रंथः वर्तते समप्राधान्ये तु मध्यमता एव। शब्दार्थ चमत्कृत्योः सममेव यत्र प्राधान्यं तादृशं काव्यं मध्यमम् एव भवति। अर्थचमत्कृतेः तत्र सत्वात् तस्य काव्यस्य अंतर्भावः मध्यम काव्ये वर्तते। अतः एतादृशं काव्यं काव्यस्य पंचमः भेदः इति स्वीकर्तुं न शक्यते। कुत्र शब्दार्थ चमत्कृत्योः सामानाधिकरण्यम् अस्ति, तुल्यता वर्तते इति प्रश्ने सति पंडितराजः
तदुत्तराय स्वनिर्मितं पद्यम् उदाहरति। तत्पद्यं वर्तते यथा उल्लासः फुल्लपङ्केरुह पटलपतन्मत्तपुष्पन्धयानां निस्तारः शोकदावानलविकलहृदाम् कोकसीमन्तिनीनाम् उत्पातस्तामसानाम् उपहतमहसां चक्षुषां पक्षपातः संघातः कोऽपि धाम्नाम् अयमुदयगिरि प्रान्ततः प्रादुरासीत्। अत्र उदयं प्राप्नुवतः उदयतः सूर्यस्य वर्णनं वर्तते। अत्र क्रिया वर्तते प्रादुरासीत्। प्रादुः आसीत्, उदितः, प्रकटितः। कुतः उदितः? तो उदयगिरि प्रान्ततः। उदयगिरिः यः वर्तते उदय पर्वतः तस्य प्रान्ततः तटात् आविर्भूतः प्रकटितः कः? तत्संघातः समूहः। कस्य केषां संघातः? संघातः हि समूहः एकस्य न भवति। अतः प्रश्नः भवति केषां? तर्हि उच्यते धाम्नाम्। धामन शब्दः अस्य अर्थः अत्र तेजः वर्तते। तद्धाम्नां तेजसां प्रकाशानां संघातः प्रकाशानां संघातरूपः सूर्यः उदयगिरि प्रान्ततः प्रादुरभवत्। स संघातः कोऽपि वर्तते। तस्य संघातस्य महिमा वस्तुतः शब्दैः प्रतिपादयितुं न शक्यते। अतः कोऽपि अनिर्वचनीय महिमा धाम्नां संघातः सूर्यः उदय पर्वत प्रान्तात् प्रादुरासीत् इति वाक्यार्थः वर्तते। पुनः अग्रे उच्यते स सूर्यः प्रकाशपुञ्जरूपः यः सूर्यः प्रकाशपुञ्जः यः वर्तते स वर्तते उल्लासः। उल्लासः अस्ति, हर्षः अस्ति, आनन्दः अस्ति। अथवा वस्तुतः अत्र उल्लासः आनन्दः अस्ति। केषाम् आनन्दः वर्तते सूर्यः? तो फुल्लपङ्केरुह पटलपतन्मत्तपुष्पन्धयानाम्। पुष्पन्धय शब्दस्य अर्थः भ्रमरः वर्तते। यः पुष्पं धयति पिबति इति पुष्पन्धयः। धेट् पाने
इति धातोः अयं शब्दः निष्पन्नः। पुष्पन्धय शब्दः भ्रमरस्य बोधकः। एष भगवान् भास्करः पुष्पन्धयानाम् आनन्दः वर्तते। पुष्पन्धयानाम् उल्लासः अस्ति। कीदृशानां पुष्पन्धयानां तो ये मत्ताः सन्ति। पुष्परसपानेन मत्ताः ये सन्ति ये विकसितानां कमलानां समूहे पतन्तः सन्ति। तो विकसितानां कमलानां समूहे निपततां मत्तानां भ्रमराणाम् अयम् उल्लासः वर्तते, हर्षः वर्तते, आनन्दः वर्तते। धाम्नां संघातः भगवान् भास्करः। तो फुल्लानि विकसितानि यानि सन्ति पंकेरुहानि। पंके कर्दमे यानि रोहन्ति उत्पद्यन्ते तानि पंकेरुहानि कमलानि। तेषां यः वर्तते पटलः समूहः तत्र फुल्लानां पंकेरुहाणां पटले समूहे पतताम् आगच्छताम् मत्तानां पुष्पन्धयानाम् अयम् उल्लासः वर्तते, आनन्दः वर्तते। भगवती भास्करे उदिते सति कमलानि विकसन्ति। ततः पुष्परसः निःसरति एवं भ्रमराः आनन्देन कमलरसं कमलमकरन्दं धयन्ति पिबन्ति। अतः कमल विकास द्वारा भगवान् भास्करः भ्रमराणाम् आनन्दजनकः अस्ति। किन्तु अत्र तथा न उक्तं फुल्लपङ्केरुह पटलपतन् मत्तपुष्पन्दयानां भ्रमराणाम् आनन्दरूपः एव आनन्दः एव वर्तते। एता दृक्पुष्पन्धयानन्दा भिन्नः वर्तते भगवान् भास्करः। उल्लासः इत्यत्र प्रथमा विभक्ति प्रातिपदिकार्थे वर्तते एवं संघातः इत्यत्रापि प्रातिपदिकार्थे प्रथमा अस्ति। द्वयोः प्रातिपदिकार्थयोः अभेदः संबंधः भवति। इतर संबंधानवच्छिन्नः विशेष्य विशेषण भावः भवति। अत्र उल्लासः अभेद संबंधेन संघाते विशेषणं भवति। अतः शाब्दबोधः भवति। अयं धाम्नां संघातः भ्रमरोल्लासा भिन्नः।
फुल्लपंकेरुह पटल पतन मंत पुष्पन धयोल्लासा भिन्नः वर्तते। उल्लास स्वरूपः एव अस्ति। पुनः कीदृशः स संघातः तर्हि उच्यते निस्तारः। अयं निस्तारः वर्तते। निस्तार शब्दस्य अत्र अर्थः दुःखस्य निस्तारः, दुःखस्य विनाशः, दुःखस्य उद्धरता अस्ति। अर्थात दुःखस्य अपसारणं दुःख विनाशः अस्ति भगवान् सूर्यः। केषां कोकसीमन्तिनीनां कोकाः ये सन्ति चक्रवाकनामानः विहंगमाः पक्षिणः तेषां सीमन्ततिन्यः याः स्त्रियः सन्ति तेषाम् अर्थात् चक्रवाकीनाम् अयं भगवान् निस्तारः वर्तते, रक्षा वर्तते, दुःखस्य उद्धरता वर्तते इति अर्थः। कीदृशीनां कोकसीमन्तिनीनां तो शोकानल शोकदावानल विकल हृदाम। शोकः स्वप्रियतमेभ्यः चक्रवाकेभ्यः यः विरहः जातः रात्रौ तेन विरहेण जन्यः यः वर्तते शोकः स एव अतिदाहकत्वेन अतिव्यथाजनकत्वेन दावानलः। वने संजातः अग्निः वर्तते तो शोकः एव वर्तते दावानलः। अतः शोकरूपः यः दावानलः वर्तते तेन विकलानि सन्ति व्याकुलानि सन्ति हृन्दि हृदयानि मनांसि यासां तासां शोकदावानल विकल हृदां कोकसीमन्तिनीनाम् अयं निस्तारः वर्तते। तेषां दुःखस्य निस्तारः विनाशः अयं भगवान् वर्तते। पौराणिकी कथा अस्ति भगवता श्रीरामेण चक्रवाक मिथुनम अभिशप्तम। रात्रौ येषां चक्रवाक मिथुनानां वियोगः भविष्यति। यतो हि संयुक्तं चक्रवाक मिथुनम सीता विरहे विलपन्तं भगवन्तं रामं उपजहास उपहसितवान् एवं उपहसितः असौ रामः चक्रवाकैः कि अयं मूर्खः स्वपत्नीं स्वसमीपे न स्थापयति। स स्वपत्नीम् आश्रमे त्यक्त्वा हिरण्मयं मृगं हर्तुं गतः। अस्य पत्नी हृता वयं तु चक्रवाकाः सहैव स्वपत्नीभिः विरमामः। अतः यतो हि
आरमामः यतो हि विश्वासः तत्र न कर्तव्यः वशित्वं तत्र नास्ति शास्त्रे नृपे च युतौ च कुतो वशित्वम् इति वर्तते। तामेव पौराणिकीं कथाम् आश्रित्य अत्र वर्णनं वर्तते। रात्रौ याः कोकसीमन्तिन्यः चक्रवाक्यः स्वप्रिय विरहजन्य शोकानलेन दग्धाः आसन् तासां कोकसीमन्तिनीनां दुःखस्य अयं निस्तारः वर्तते। भगवती भास्करे समुदिते सति चक्रवाकौ संयुज्येते। चक्रवाकः चक्रवाक्या संयुज्यते। यतो हि रात्रौ एव भगवतः शापः आसीत्। तो शोकदावानल विकल हृदां कोकसीमन्तिनीनाम् अयं निस्तारः अस्ति। दुःखस्य उद्धारः वर्तते। उद्धरता अस्ति किन्तु उक्तं दुःखोद्धारः अस्ति। एवं तेज एवं धाम्नाम् अयं कोऽपि संघातः शोकदावानल विकल मानस कोकसीमन्तिनी दुःख निस्तारा भिन्नः वर्तते। एवं निस्तार पदार्थः संघात पदार्थेन अभेदेन विशेषणं भवति। पुनः कीदृशः अयं वर्तते? उत्पातः तामसानाम् उपहतमहसाम् एवं अयं भगवान भास्करः यः वर्तते स तामसानां तमसः समूहः तामसः अंधकारस्य समूहः तामसः अतः तमः समूहानाम् अंधकाराणाम् अयम् उत्पातः विनाशसूचकः वर्तते। उत्पातः यः भवति उल्कापातादिः तद् विनाशं सूचयति। अतः उत्पातः अयं विनाशः वर्तते। केषां तामसानां यैः तामसैः महः तेजः उपहतं प्रकाशः समाप्तः प्रकाशः विनाशितः। तो उपहतं विध्वस्तं विनाशितं महः तेजः प्रकाशः यैः तेषां तामसानाम् अंधकार समूहानाम् अयम् उत्पातः वर्तते। भगवान भास्करः पुनः चक्षुषां पक्षपातः अस्ति। रात्रौ हि चक्षुंसि रूपग्रहणे समर्थानि न भवन्ति, किन्तु भगवती उदिते सति चक्षुंसि रूपग्रहणे समर्थानि भवन्ति। एवं यः पक्षपाती भवति
स साहाय्यम आचरति, तो भगवान भास्करः चक्षुषाम नेत्राणाम साहाय्यम करोति। अतः चक्षुषाम पक्षपाती वर्तते, सहायकः वर्तते, किंतु पक्षपाती शब्दः न प्रयुक्तः, पक्षपातः अस्ति। सहकारी वर्तते इति भावः भवति। इत्थं धाम्नाम् अयं कोऽपि संघातः भ्रमणानाम् आनंदेन अभिन्नः अस्ति, आनंदरूपः अस्ति। एवं कोकसीमन्तिनीनां दुःखस्य निस्ताररूपः अस्ति, अंधकाराणाम् उत्पातरूपः अस्ति। चक्षुषां पक्षपातरूपः, पक्षपाता भिन्नः। धाम्नाम् अयं संघातः उल्लासा भिन्नः, निस्तारा भिन्नः, उत्पाता भिन्नः, पक्षपाता भिन्नश्च वर्तते। भावः अस्ति कमल विकासेन भ्रमराः आनन्दम् अनुभवन्ति, अतः आनन्दजनकः अयम् अस्ति। अयं दुःख विनाशकः अस्ति। कोकसीमन्तिनीनां दुःखस्य विनाशकः वर्तते, अंधकाराणामपि विनाशकः अस्ति। एवं चक्षुषां सहकारी भवति। अत्र पद्ये शब्दजन्या चमत्कृतिः, अर्थजन्या चमत्कृतिः या वर्तते, तयोः सामानाधिकरण्यं वर्तते। तयोः चमत्कृत्योः मध्ये का प्रधानभूता, का च गुणभूता इति वक्तुं न शक्यते। यतो हि अत्र वृत्त्यनुप्रास नामकः अलङ्कारः वर्तते। एकस्यैव व्यञ्जनस्य पुनः पुनः प्रयोगः असकृत आवृत्तिः वृत्त्यनुप्रासः भवति। अत्र वृत्त्यनुप्रासा लङ्कारः अपि वर्तते। तस्य प्राचुर्यम् अस्ति, यथा फुल्लपङ्के रुहपटलपतन्। अत्र पङ्के प, पटल प, पतन प। एवं अग्रे लकारस्य शोकदावानलहृदां कोकसीमन्तिनीनाम् इत्यादौ ककारादीनां, पुनः सकारस्य च असकृत आवृत्तिः अस्ति, अतः वृत्त्यनुप्रासः वर्तते। एवं शब्दः यः अत्र वर्तते स ओजो गुणं प्रकाशयति। भगवान भास्करः ईदृशः शूरः उत्साहवान्, अतएव उत्साहवान् यः भवति शूरः स परम उपकरोति। अतः ओजो गुण प्रकाशकः अत्र अस्ति। शब्दः दीर्घः समासः यत्र वर्तते, अतः ओजो गुण प्रकाशकः शब्दः अस्ति। एवं
श्रुति मात्रेण अत्र शब्दाः स्वार्थं समर्पयन्ति, अतः प्रसाद गुणः अपि यत्र वर्तते। श्रवण मात्रेणार्थबोधकत्वं येषु शब्देषु भवति तादृश शब्दानां प्रयोगे प्रसाद गुणः अस्ति भवति। अतः चक्षुषां पक्षपातः उल्लासः निस्तारः इत्यादि शब्दश्रवणेन अत्र प्रसाद गुणस्य प्रकाशनं भवति। एवं शब्दगता अपि च मत्कृतिः अस्ति। एवं अर्थालंकारः अपि वर्तते। तत्र रूपकालंकारः अस्ति। प्राचीनाः आलंकारिकाः उपमेये उपमानस्य आरोपं रूपकं मन्यन्ते। अत्र उल्लासाभेदः, निस्ताराभेदः, उत्पाताभेदः एवं चक्षुषां पक्षपातस्य अभेदः भगवती भास्करे आरोपितः अस्ति। यथा उच्यते मुखं चंद्रः, तो मुखे चंद्रस्य अभेदः तत्र आरोपितः भवति। पूर्वं अभिधा प्रयोज्यः शाब्दबोधः भवति चंद्राभिन्नं मुखम, किंतु अयं बोधः बाधितः। अतः पश्चात् लक्षणया चंद्रसदृशाभिन्नं मुखम इति बोधः भवति। चंद्रपदेन लक्षणया चंद्रसदृश रूपः अर्थः उपस्थाप्यते। तथैव अत्र उल्लास निस्तार उत्पात पक्षपातानाम् अभेदः धाम्नां संघाते सूर्ये आरोपितः अस्ति। अतः रूपकं वर्तते। शोकदावानलहृदां विकलहृदाम्, अत्रापि शोके दावानलस्य अभेदः आरोपितः वर्तते। दावानलगतं यद्दाहकत्वं वर्तते तदेव दाहकत्वं शोके प्रतिपादयितुं दावानलाभेदः शोके आरोपितः अस्ति। अतः रूपकालंकारः अस्ति। किंतु अन्ये आलंकारिकाः कथयन्ति यत् यत्र सादृश्यं भवति तत्सदृश पदार्थस्यैव आरोपः रूपकालंकारः उच्यते। यथा चंद्रः आह्लादकत्वेन मुखस्य सदृशः भवति, अतः चंद्राभेदः मुखे आरोपितः यदा भवति तदा रूपकालंकारः। किंतु यत्र सादृश्यं न भवति
कश्चन अन्यः संबंधः भवति तत्र तु रूपकं स्वीकर्तुं न शक्यते। यथा आयुर्घृतम् आयुषी घृते आयुषः अभेदः अत्र आरोपितः, किंतु लक्षणया अर्थः भवति आयुष कारणं घृतम्, आयुष कारणा भिन्नं घृतं वर्तते इति लक्षणया बोधः, किंतु पूर्वम् आयुर्भिन्नं घृतम्। अत्र आयुषः घृतेन सादृश्यं नास्ति एवं घृतस्य आयुषा सादृश्यं नास्ति, अपितु कार्यकारण भावः वर्तते। अत्र कार्यकारण भावयोः अभेदेन कथनम् अस्ति, अतः अत्र रूपकं नास्ति। एतादृशे स्थले प्राञ्चः हेतुनामकम् अलङ्कारं स्वीकुर्वन्ति स्म। हेतोः हेतुमता सह अभेदः हेत्वलङ्कारः उच्यते। अतः अत्र हेत्वलङ्कारः अस्ति। शोकदावानल इत्यत्र तु सादृश्यं वक्तुं शक्यते। शोके हि दुःखजनकत्वम् अस्ति, दावानलेपि दुःखजनकत्वम् अस्ति। एवं संतापकत्वम् उभयत्र वर्तते। यतः संतापकत्वेन शोकानलयोः सादृश्यात् भवतु नाम रूपकालंकारः, किंतु उल्लासः यः वर्तते, आनंदः यः वर्तते, स तु सूर्यस्य कार्यम् अस्ति। उदितेन सूर्येण जन्यः भवति, उदितेन सूर्येण भ्रमराणाम् आनंदः जन्यते, कोकसीमन्तिनीनां दुःखस्य निस्तारः क्रियते, तामसानां विनाशः क्रियते, चक्षुषां सहकारश्च विधीयते। तो उल्लासादयः अत्र कार्यभूताः सन्ति। धाम्नां संघातः यः अयं सूर्यरूपः यः पदार्थः स तु कारणम् अस्ति। तर्हि कार्यकारणयोः यत्र अभेदेन कथनं भवति, यत्र शुद्धा लक्षणा भवति, तत्र हेत्वलङ्कारः स्वीकरणीयः। अतः अत्र हेत्वलङ्कारः चमत्कारी अस्ति। एवं रूपकम् अपि शोकदावानल इत्यत्र वर्तते। तो रूपकम् हेत्वलङ्कारश्च अर्थालङ्कारौ आभ्याम् अलङ्काराभ्याम् विशिष्टः अत्र वाच्यार्थः चमत्कारी अस्ति। तथैव वृत्त्यनुप्रास विशिष्टः, वृत्त्यनुप्रासालङ्कारालङ्कृतः, ओजो गुणव्यञ्जकः शब्दः एवं प्रसाद गुणव्यञ्जकः शब्दोपि तथैव चमत्कारी भवति, चमत्कारजनकः भवति। इत्थं शब्दजन्य चमत्कृतेः अर्थजन्य चमत्कृतेश्च यत्र प्राधान्यं
समम एव वर्तते। अत्र एवं न वक्तुं शक्यते यत् शब्दार्थ चमत्कृत्युपस्कृता अर्थ चमत्कृति अस्ति अथवा अर्थ चमत्कृत्या उपस्कृता शब्द चमत्कृति ही वर्तते। तो एतादृशे स्थले पंचमं काव्यं स्वीकरणीयं न वा स्वीकरणीयम् इति प्रश्ने सति उत्तरं दीयते न स्वीकरणीयम्। एतादृशे स्थले मध्यम काव्यता स्वीकरणीया। तदेव अग्रे उच्यते अत्र उल्लासः फुल्लपङ्केरुः इति पद्ये वृत्त्यनुप्रास प्राचुर्यात् वृत्त्यनुप्रासस्य असकृदावृत्तस्य समान व्यंजन रूपस्य वृत्त्यनुप्रासस्य प्राचुर्यात् आधिक्यात् ओजो गुण प्रकाशकत्वाच्च ओजो नामकः यः गुणः तस्य प्रकाशकत्वात् व्यंजकत्वात् शब्दस्य च एवं प्रसाद गुण योगात् अनन्तरम् एव अधिगतस्य रूपकस्य हेत्वलङ्कारस्य वा वाच्यस्य रूपकस्य हेत्वलङ्कारस्य वा वाच्यस्य चमत्कृत्योः चमत्कारयोः तुल्यस्कन्धत्वात् समानरूपत्वात् सममेव प्राधान्यम् तुल्यमेव प्राधान्यं वर्तते। तुल्यस्कन्धे तुल्यः स्कन्धः ययोः ते तुल्यस्कन्धे अर्थात् समाने एते शब्दार्थजन्ये चमत्कृति स्तः अतः समं प्राधान्यम्। ययोः पुरुषयोः स्कन्धः परिणामेन समानः भवति तौ तुल्यस्कन्धौ उच्यते। तुल्यस्कन्धत्वं यत्र भवति तत्र समानता भवति। यतः तुल्यस्कन्ध शब्दः अत्र समपरः शकटे शकटे योजितौ द्वौ बलिवर्दौ यथा स्वस्कन्धेन समान रूपेण शकटं वहतः तथैव अत्र शब्दः अर्थश्च उभौ तुल्यामेव चमत्कृतिं जनयतः तज्जन्ययोः चमत्कृत्योः अत्र समत्वं वर्तते। अतः तयोः चमत्कृत्योः समत्वात् गुणप्रधान भावः विशेष्य विशेषण भावः कल्पयितुं न शक्यते। यत् शब्द चमत्कृत्युपस्कृता अर्थ चमत्कृति ही अस्ति। एवं कथने तु शब्द चमत्कृति अर्थ चमत्कृतेः विशेषणत्वेन उच्यते त एवं वक्तुं न शक्यते। एवं अर्थ चमत्युपस्कृता शब्द चमत्कृति अत्र अस्ति। तो शब्द चमत्कृति प्रधानभूता अर्थ चमत्कृति तत्र
गुणभूता वर्तते इति न वक्तुं शक्यते। तुल्ययोः हि समयोः हि विशिष्य विशेषण भावः न भवति। गुणानां च परार्थत्वात् दसंबन्धः समत्वात् यथा द्वयोः गुणयोः द्वयोः विशेषणयोः मध्ये गुण प्रधान भावः कल्पयितुं न शक्यते। राज्ञः द्वयोः मन्त्रिणोः मध्ये समानयोः मन्त्रिणोः मध्ये अयं मन्त्री प्रधानभूतः अयं तस्य गुणभूतः इति वक्तुं न शक्यते। तथैव अत्रापि अस्ति तुल्यस्कन्धत्वात् सममेव प्राधान्यम् अस्ति। अतः एतादृशे स्थले काव्यस्य पंचमः भेदः इति न स्वीकरणीयम्। वस्तुतः काव्यस्य चत्वारः एव भेदाः स्वीकरणीयाः। उत्तमोत्तमं यत्र वाच्यापेक्षया प्रधानं चमत्कारी व्यंग्यं भवति। उत्तमं काव्यं यत्र वाच्यापेक्षया अप्रधानं चमत्कारी व्यंग्यं भवति। पुनः मध्यमं काव्यं यत्र व्यंग्यम् अस्फुटं भवति तत्र शब्द चमत्कृत्या उपस्कृता अर्थचमत्कृतिः प्रधानभूता भवति। अन्तिमम् अधमं काव्यं यत्र शब्दचमत्कृत्या उपस्कृता यत्र अर्थचमत्कृत्या उपस्कृता शब्दचमत्कृतिः प्रधानं भवति। इत्थं पंडितराजेन काव्यस्य चत्वारः भेदाः प्रतिपादिताः। पुनः अग्रे उत्तमोत्तम काव्यस्य भेदाः प्रतिपाद्यन्ते। उत्तमोत्तम काव्यमेव प्राचाम् आनंदवर्धनादीनां मते ध्वनि शब्देन ध्वनि काव्य शब्देन उच्यते। असौ उत्तमोत्तम काव्य रूपः प्रकारः पंचधा भवति इति अग्रे निरूपितम्। एतद् विषये अथवा एतद् विषयकः यः ग्रन्थः वर्तते तद् विषये आगामिनि दिने विचारः करिष्यते। पंच प्रकाराः उत्तमोत्तम काव्यस्य विचारिताः। तदनन्तरं रसस्वरूप निरूपण प्रकरणं प्रारभते। अस्तु अद्य एतावदेव।